ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಅಪಾರ ಐಶ್ವರ್ಯ ಪ್ರಾಪ್ತಿಗೆ ಸಹಾಯ ಮಾಡುವ ಯೋಗ ಇಂದ್ರಯೋಗ. ಇದು ಇಂದ್ರಯೋಗದ ದಿನ ಮತ್ತು ಇಂದು ನಾವು ಅಪಾರ ಸಂಪತ್ತು ಮತ್ತು ಐಶ್ವರ್ಯವನ್ನು ಕೊಡುವ ಕುಬೇರ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ತಲತಲಾಂತರದವರೆಗೂ ಕೂತು ತಿನ್ನುವಷ್ಟು ಸಂಪತ್ತು ದೊರೆಯುತ್ತದೆ. ಧಾನ್ಯಲಕ್ಷ್ಮಿ ಮತ್ತು ಧೈರ್ಯಲಕ್ಷ್ಮಿಯರು ಮನೆಯಲ್ಲೇ ವಾಸಿಸುತ್ತಾರೆ. ದಯೆ ಮತ್ತು ಧರ್ಮ ಪಾಲನೆ ಮಾಡುವ ಸದ್ಬುದ್ಧಿ ದೊರೆಯುತ್ತದೆ ಮತ್ತು ಅಷ್ಟಲಕ್ಷ್ಮಿಯರ ಕೃಪೆಯೂ ದೊರೆಯುತ್ತದೆ. ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ಸಂಪತ್ತು ಮತ್ತು ಐಶ್ವರ್ಯದ ನಡುವೆ ಇರುವ ವ್ಯತ್ಯಾಸವನ್ನು ತಿಳಿದುಕೊಳ್ಳೋಣ. ಸಂಪತ್ತು ಅಂದರೆ ಹಣಕಾಸಿಗೆ ಸಂಬಂಧಪಟ್ಟದ್ದು ಮತ್ತು ಐಶ್ವರ್ಯ ಅಂದರೆ ಅಷ್ಟೈಶ್ವರ್ಯ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಧನುರ್ಮಾಸದಲ್ಲಿ ಇನ್ನೂ ಎಷ್ಟು ಶನಿವಾರ ಉಳಿದಿದೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಬಿ 2. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ರಘು ಕೆ ಭಟ್. ರಘು ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಮುಂದುವರಿಸಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಇದರಲ್ಲಿ ಯಾವುದು ಕುಬೇರ ದೇವರ ಹೆಸರು? A Brihaspati, B Vitteshwara, C Indrakshi, D Indra. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಕುಬೇರ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಕುಬೇರಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಆನ್ಲೈನಿಂದ ದೀಪದ ಬತ್ತಿಯನ್ನು ಖರೀದಿಸಲು ಇಚ್ಛಿಸಿದರೆ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ದೀಪದ ಬತ್ತಿಯನ್ನು ಖರೀದಿಸಬಹುದು. ಶ್ರೀ ಕೃಷ್ಣ ಜ್ಯೋತಿಷ್ಯಾಲಯ, ಉಡುಪಿಯ ಪ್ರಖ್ಯಾತ ಜ್ಯೋತಿಷ್ಯ ವಿದ್ವಾಂಸರು ದೈವಜ್ಞ ಶ್ರೀ ವಿದ್ಯಾತೀರ್ಥ ಪ್ರಸನ್ನ ಭಟ್. ನಿಮ್ಮ ಸಮಸ್ಯೆ ಯಾವುದೇ ಇದ್ದರೂ ತುಳುನಾಡಿನ ದೈವಾರಾಧನೆಯಿಂದ ಹಾಗೂ ಶ್ರೀಕೃಷ್ಣ ದೈವಿಕ ಶಕ್ತಿಯಿಂದ ಶಾಶ್ವತ ಪರಿಹಾರ ಮಾಡಿಕೊಡುತ್ತಾರೆ. ಧಾನ್ಯಲಕ್ಷ್ಮೀ ಸಮಾರಾಧ್यो ಧೈರ್ಯಲಕ್ಷ್ಮೀ ವಿರಾಜಿತಃ ದಯಾರೂಪೋ ಧರ್ಮಬುದ್ಧಿಃ ಧರ್ಮ ಸಂರಕ್ಷಣೋತ್ಸುಕಃ ಅಷ್ಟಲಕ್ಷ್ಮ್ಯಾ ಸಮಾಯುಕ್ತಃ ಅವ್ಯಕ್ತೋ ಅಮಲ ವಿಗ್ರಹಃ. ಧಾನ್ಯಲಕ್ಷ್ಮೀ ಸಮಾರಾಧ್यो ಧೈರ್ಯಲಕ್ಷ್ಮೀ ವಿರಾಜಿತಃ ದಯಾರೂಪೋ ಧರ್ಮಬುದ್ಧಿಃ ಧರ್ಮ ಸಂರಕ್ಷಣೋತ್ಸುಕಃ ಅಷ್ಟಲಕ್ಷ್ಮ್ಯಾ ಸಮಾಯುಕ್ತಃ ಅವ್ಯಕ್ತೋ ಅಮಲ ವಿಗ್ರಹಃ. ಧಾನ್ಯಲಕ್ಷ್ಮೀ ಸಮಾರಾಧ್यो ಧೈರ್ಯಲಕ್ಷ್ಮೀ ವಿರಾಜಿತಃ ದಯಾರೂಪೋ ಧರ್ಮಬುದ್ಧಿಃ ಧರ್ಮ ಸಂರಕ್ಷಣೋತ್ಸುಕಃ ಅಷ್ಟಲಕ್ಷ್ಮ್ಯಾ ಸಮಾಯುಕ್ತಃ ಅವ್ಯಕ್ತೋ ಅಮಲ ವಿಗ್ರಹಃ. ಧಾನ್ಯಲಕ್ಷ್ಮೀ ಸಮಾರಾಧ್यो ಧೈರ್ಯಲಕ್ಷ್ಮೀ ವಿರಾಜಿತಃ ದಯಾರೂಪೋ ಧರ್ಮಬುದ್ಧಿಃ ಧರ್ಮ ಸಂರಕ್ಷಣೋತ್ಸುಕಃ ಅಷ್ಟಲಕ್ಷ್ಮ್ಯಾ ಸಮಾಯುಕ್ತಃ ಅವ್ಯಕ್ತೋ ಅಮಲ ವಿಗ್ರಹಃ. ಧಾನ್ಯಲಕ್ಷ್ಮೀ ಸಮಾರಾಧ್यो ಧೈರ್ಯಲಕ್ಷ್ಮೀ ವಿರಾಜಿತಃ ದಯಾರೂಪೋ ಧರ್ಮಬುದ್ಧಿಃ ಧರ್ಮ ಸಂರಕ್ಷಣೋತ್ಸುಕಃ ಅಷ್ಟಲಕ್ಷ್ಮ್ಯಾ ಸಮಾಯುಕ್ತಃ ಅವ್ಯಕ್ತೋ ಅಮಲ ವಿಗ್ರಹಃ. ಧಾನ್ಯಲಕ್ಷ್ಮೀ ಸಮಾರಾಧ್यो ಧೈರ್ಯಲಕ್ಷ್ಮೀ ವಿರಾಜಿತಃ ದಯಾರೂಪೋ ಧರ್ಮಬುದ್ಧಿಃ ಧರ್ಮ ಸಂರಕ್ಷಣೋತ್ಸುಕಃ ಅಷ್ಟಲಕ್ಷ್ಮ್ಯಾ ಸಮಾಯುಕ್ತಃ ಅವ್ಯಕ್ತೋ ಅಮಲ ವಿಗ್ರಹಃ. ಧಾನ್ಯಲಕ್ಷ್ಮೀ ಸಮಾರಾಧ್यो ಧೈರ್ಯಲಕ್ಷ್ಮೀ ವಿರಾಜಿತಃ ದಯಾರೂಪೋ ಧರ್ಮಬುದ್ಧಿಃ ಧರ್ಮ ಸಂರಕ್ಷಣೋತ್ಸುಕಃ ಅಷ್ಟಲಕ್ಷ್ಮ್ಯಾ ಸಮಾಯುಕ್ತಃ ಅವ್ಯಕ್ತೋ ಅಮಲ ವಿಗ್ರಹಃ. ಧಾನ್ಯಲಕ್ಷ್ಮೀ ಸಮಾರಾಧ್यो ಧೈರ್ಯಲಕ್ಷ್ಮೀ ವಿರಾಜಿತಃ ದಯಾರೂಪೋ ಧರ್ಮಬುದ್ಧಿಃ ಧರ್ಮ ಸಂರಕ್ಷಣೋತ್ಸುಕಃ ಅಷ್ಟಲಕ್ಷ್ಮ್ಯಾ ಸಮಾಯುಕ್ತಃ. अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः। अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः। अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः। व्यक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः। अव्यक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः। अव्यक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः। अव्यक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः। धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो अमलविग्रहः।